अंतरिक्षेपयोधाः पायस्वातेः प्रथमशे विष्णोस्तृप्तेष्ठो विष्णोर्सूरसि विष्णोर्ध्रुवोऽसि दधिष्णानमः ॐ तदिक्राणो अस्वस्य वादेनः सुरभेन मोकागारद्राणते श्रितो घृतमवस्य धाम्मा आनक्वधमावह मादयस्य स्वाहा कृतं रेखामावक्षि हव्यं नक्तमुतो कसो मधुमत्पार्थिवः गौरजः मदिद्यौरसुनः पिता मधुमान्यो वनस्पतिर्धमासु सूर्यः वयं समर्पयामि शर्कराष्टानमः ओम अपाकं रसमद्वयस्य गो सूर्ये भो प्रणामतमं सरस्वती दो पञ्चदासु देशे भवघोषो व्रजतां परुकाम्बरो गन्धस्ते सोममवतु मगम्बरो गन्धसे सोमवतु मदायरसो नमः बाहुभ्यां दते नमायते रुद्रशिवा तनुरघोरा पापका